यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे। ऊर्ध्वमूलमध शाखम् अश्वत्थं प्राहुर्यं दन्दासि यस्य पर्णानि यस्तं वेदस्य वेदित अधश्वधर्मं प्रशितासि शाखा गुण प्रबुद्धा विषय प्रवाल अधश्वमूलं निनुषन्ततामि कर्मानुबन्धीनि मनोसलोके न रूपमशे तथोपलभ्यते नान्तो न चापि न च सम्प्रशिष्ट अश्वत्थमेनं सुदृढमूलं न चाङ्ग जित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता निर्वतन्ति भूयत्वमेव चाज्यं पुरुषं प्रपद्ये यत प्रवृत्ति परिशिता पुराणि निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्याभिनिवृत्तकामा द्वन्द्वे विमुक्ता सुखदुःखसङ्गे गच्छन्त मूढा पदमव्ययं तत् न तद्भाषिते सूर्यो न शशाङ्को न पावक यद्गत्वा न निर्वतन्ते तद्धाम परमं ममेवांशो जीवलोके जीवभूत सनातन मनसस्थानि इंद्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्चाप्युत्कामतीश्वर गृहीत्वेतानि संयाति वायुर्गन्धानि भाषया स्तोत्रं चक्षुस्पर्शनं च रसनं गानमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते उत्क्रामतं शितं वापि उज्जानं वा गुणानुत विगुणानानुपश्यन्ति पश्यति ज्ञानचक्षुष यतन्तो भूतात्मानो नीनं पश्यन्ति ते यदादित्यगतं तेजो जगत् भाषयते किलं यच्चन्द्रमसि यच्चाज्ञो तेजो विद्धिमम गामा विश्यते भूतानि कूटस्थोक्षर उच्यते उत्तमा पुरुषस्वन्य परमात्मे चिदयत यो लोकत्रयमा विश्व विभज्य वेश्वर लक्ष्माक्षरमति तोहमक्षरादपि चोत्तम यतोऽस्मि लोके वेदे च प्रथित पुरुषोत्तम सर्वविध भजति मां सर्वभावेन भारत इति गुह्यतं शास्त्र इदमुक्तमया नघ एतद्वा बुद्धिमानस्य वृत्तकृत्यस्य भारत अथ 15 अध्यायः समाप्तः।